नमस्ते भगिनी। नमस्ते। ॐ श्री गुरुभ्यो नमः। ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ चतुर्विंशतितमं दशकं प्रह्लादचरितवर्णनम्। हिरण्याक्षे पौत्रिप्रवरवपुषा देव भवता हते शोकक्रोधग्लपितधृतिरेतस्य सहजः। हिरण्यप्रारम्भः कशिपुरमरा रातिसदसि प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो विधातारङ्घोरं स खलु तपसि त्वां चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनम् वरल्लब्ध्वा दृप्तो जगदिह भवन् नायकमिदं परिक्षुन्दन्निन्द्रा दहरत दिवं त्वामगणयन् निहन्तुं त्वां भूयस्तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा नदन्नुश्चैस्तत्राप्यखिलभुवनान्ते च मृगयन् भियायातं मत्वा स खलु जितकाशी निववृते ततोऽस्य प्रह्लादसमजनिसुतो गर्भवसतौ मुने वीणापाणे रधिगतभवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समेत्यत् त्वयि रतिं गतस्त्वद्भक्तात्वन् वरद परमोदाहरणतां सुरारीणां हास्यन् तव चरणदास्यन् निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरशिक्षच्चिरममुम् गुरुप्रोक्तं चासविदमिदमभद्राय दृढमित्यपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठं किमिति परिपृष्ठेत्थ तनये भवद्भक्तिवर्यामभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर्पैर्दष्टोऽप्यनशनगराहार विधुतः गिरीन्द्रावक्षिप्तोऽप्यहह परमात्मन् नयि विभो त्वयिन्यस्तात्मत्वात् किमपि न निपीडामभजत ततः शङ्काविष्टः स पुनरतितुष्टोऽस्य जनकः गुरुक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरं रुषान्धं
प्राहैनं कुलहतककस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरोय मगधीत् अरे क्वासौ सकलजगदात्मा हरिरिति प्रभिन्ते स्म स्तम्भन् चलितकरवालो दितिसुतः अतः पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पुनः पवनपुरवासिन् मृडय माम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते उत्तमं भगिनी उत्तमं fourth sloka first pada and fourth pada one more time I just want to make sure I heard it properly ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ okay fourth line गतस्त्वद्भक्तानां वरद परमोदाहरणताम् very good ninth second pada रुषान्धप्राह्यैनं कुलहतककस्ते बलमिति okay भगिनी उत्तमं भगिनी धन्यवादः नमस्ते भगिनी नमस्ते भगिनी yes भगिनी हत चतुर्विंशतितमं दशकं प्रह्लादचरितवर्णनम् हिरण्याक्षे पौत्रिप्रवरवपुषा देवभवता हते शोकक्रोधग्लपितधृतिरे तस्य सहजः हिरण्यः प्रारम्भः कशिपुरमराराति सदसि प्रतिज्ञामातेने तव किल वदार्थं मधुरिपो विधातारं घोरं सकलु तपसि त्वान चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनम् वरल्लब्ध्वा दृप्तो जगदिह भवन्नायकमिदम् परिक्षुन्दन्निन्दन्ध्रा दहरत दिवन् त्वामगणयन् निन्द्रा दहरत दिवन् त्वामगणयन् निहन्तुं त्वां भूयस्तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दथित हृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्राप्यखिल भुवनान्ते च मृगयन् भियायातं मत्वा सकलु जितकाशी निववृते ततोऽस्य प्रह्लादस्समजनित्सुतो गर्भवसतौ मुनिर्वीणापाणे रथिगतभवत् भक्तिमहिमा स वै जात्यादैत्यः शिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणता सुरारीणां हास्यन् तव चरणदास्या निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरशिशिक्षिर ममम् गुरुप्रोक्त
तञ्चासा विदमिदमभद्राय दृढमित्यपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठं किमिति परिपृष्टे ततनये भवद्भक्त्यो वर्यामभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमतितो दिग्गजगणैः महासर्पैर्दष्टो प्यनशनगराहारविधुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नै विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः गुरुत्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये स पुनरनुगान्दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमसिषत् पिता शृण्वन् बालप्रकरमखिल त्वत्स्तुतिपरम् रुषान्तः प्राहैनं कुलहतकस्ते बलमिति बलं मे वैकुण्ठस्तव च जगताञ्चापि सबलं स एव त्रैलोक्यं सकलमिति धीरो यमगधीत् अरे क्वासौ सकल जगदात्मा हरिरिति प्रबिन्ते स्मस्तम्भन् चलितकरवालो दितिसुतः अतः पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडयमा नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते उत्तमं भगिनी उत्तमं धन्यवादः भगिनी नमस्ते भगिनी यस् नमस्ते अथ चतुर्विंशतितमं दशकं प्रह्लादचरितवर्णनं हिरण्याक्षे पौत्रीप्रवरवपुषा देवभवता हते शोकक्रोधग्लपितधृतिरेतस्य सहजः हिरण्यप्रारम्भः कशिपुरमरारातिसदत्सि प्रतिज्ञामातेने तव किल वधार्तं मधुरिपो विधातारं घोरं स खलु तपसि त्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनम् वरल्लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्रादहरतदिवन् त्वामगणयन् निहन्तुं त्वां भूयस्तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्राप्यखिलभुवनान्ते च मृगयन् भियायातं मत्वा स खलु जितकाशीनिववृते ततोऽस्य
प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणे रधिगत भवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणताम् सुरारीणां हास्यन्तव चरण दास्यन्निजसुते सदृष्ट्वा दुष्टात्मा गुरुभिरशिशिक्षच्छिरममुम् गुरुप्रोक्तं चासाविदमिदमभद्राय दृढमित्यपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठं किमिति परिपृष्टेऽथ तनये भवद्भक्तिवर्यामभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर्पैर्दष्टोऽप्यनशनगराहारविधुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नयि विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः गुरूक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरं रुषान्धः प्राहैनं कुलहतककस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत् अरे क्वासौ सकलजगदात्मा हरिरिति प्रभिन्ते स्मत्स्तम्भं चलितकरवालोदितिसुतः अतः पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते Very good, Bhagini. Only two plays, Uttamam Bhagini. Two plays, just I want to hear. First sloka, third pada. हिरण्यप्रारम्भः कशिपुरमराराति सदसि Very good, Bhagini. I want to hear each letter. Eighth sloka, third pada. Same thing. 7, 8. Which pada Bhagini? Third. गुरोश्चासान्निध्ये पुनरनुगान्दै One more time, start from the beginning. गुरोश्चासान्निध्ये स पुनरनुगान्दैत्यतनयान्. Very good, Bhagini. Very good. That's all. Dhanyawad. Namaste, Bhagini. नमस्ते भगिनी अथ चतुर्विंशतितमं दशकं प्रह्लादचरितवर्णनं हिरण्याक्षी पुत्रिप्रवरवपुषा देवभवता हते शोकक्रोधक्लपितधृतिरेतस्य सहजः हिरण्यप्रारम्भः कशिपुरमराराति सदसि
प्रतिज्ञा मातेने तव किल वधार्थं मधुरिपो विधातारं घोरं सकलु तपसित्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगात्यैर्निधनं वरल्लब्ध्वा धृप्तो जगदिह भवन् नायकमिदं परिक्षुन्दन्निन्द्रादहरत दिवन् त्वामगणयन् निहन्तुं त्वां भूयस्तव पदमवाप्तस्य चरिपोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्राप्यखिल भुवनान्ते च मृगयन् भियायातं मत्वा स खलु जितकाशी निववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणेरधिकत भवत् भक्तिमहिमा स वै जात्या दैत्य शिशुरपि समेत्य त्वयि रतिं कतस्त्वद्भक्तानां वरद परमोदाहरणताम् सुरारीणां हास्यन् तव चरणतास्यन् निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरशिक्षच्चिरममुं गुरुप्रोक्तं चासाविदमिदम भद्राय दृढमेद्यपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठं किमिति परिपृष्टेद तनये पृष्ठेत तनये भवद्भक्तिवर्यामभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सगजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्ध सुबहुमतितो दिग्गजगणैः महासर्पैर्दष्टोऽप्यनशनगराहारविधुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नयि विभो त्वयिन्यस्तात्मत्वात् किमपि न निपीडामभजत ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः गुरुक्त्या दत्केहे किल वरुणपाशैस्तमरुणतु कुरोश्च सान्निध्ये स पुनरनुगान्त्यैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलं त्वस्तुतिपरं रुषान्धः प्राहैनं कुलहतक कस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत् अरे क्वासौ सकल जगदात्मा हरिरिति प्रबिन्धे स्म स्तम्भं चलितकरवालो दितिसुतः अतः पश्चाद् विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् भवनपुरवासिन् मृडय माम्
नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते Uttamam Bhagini Uttamam. So, to couple of one place, I just wanted to make sure. Fourth sloka, third pada. Just want to make sure I hear each letter. स वै जात्या दैत्यः शिशुरपि समेत्य त्वयि रतिम् Very good, Bhagini. Fifth, third and fourth combined. गुरुप्रोक्तं चासविदमिदमभद्राय दृढमिद्यपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे Very good. Eighth, third. कुरुश्चासान्निध्ये स पुनरनुगान्दैत्यतनयान् Daityathana. Very good, Bhagini. Uttamam Bhagini. धन्यवाद भगिनी Namaste, Bhagini. नमस्ते भगिनी स्टार्ट ओके अथ चतुर्विंशतितमं दशकं प्रह्लादचरितवर्णनम् हिरण्याक्षो भोत्रिप्रवरवपुषा देवभवता हते शोकक्रोधः किल पिधृतिरेतस्य सहजः हिरण्यप्रारम्भः कचिपुरमरा रातिसदसी प्रदिज्ञामातेने तव किल वदार्थं मतुरिपो वितातारङ्गोरं सकलु तपसिद्वानचिरतः पुरसाक्षात् कुर्वन् सुरनरमृगाद्यैरनितनं वरल्लप्त्वा तृप्तो जगदिह भवन् नायकमितं परिक्षुन्तन्निन्द्रातकरददिवन् त्वामगणयन् निगन्तुं त्वां भूय तव पदमवाप्तस्य चरिपोः बहिर्दृष्टेरन्तर्ददितहृदये सूक्ष्मबभुषा न तन्वुच्चैतद्राभ्य किल भुवनानन्दे च मृगयन् पियायातं मत्वा सकलु जिदकाशी निववृते ततोष्य प्रह्लादः समजनि सुतो गर्भवसतौ मुनोर्वीणापानेरतिगदभवत् भक्तिमहिमा स वै जात्या दैत्यश्चिचुरभिसमेत्य त्वयि रतिं ततस्त्वद्भक्तानौ व्रतपरमोद हरणताम् सुरारीणामास्यन् तव चरण तास्यन् निजसुते सदृष्ट्वा तुष्टात्मा कुरुपिरचि शिक्षक्शिरममुं गुरुप्रोक्तं चाचाविदमिदम भद्राय दृढमिद्यपाकुर्वन् सर्वन् तव चरणभक्त्यैव ववृते अतीतेषु श्रेष्ठं किमति परिपृष्टेत तनये भवद्भक्तिवर्यामभिघटति पर्याकुल धृतिः गुरुभ्यो रोषित्वा सहजमधिरस्येत्य विविधन् वतोपायानस्मिन् व्यतनुत भवत् तात शरणे ससूलैराविद्ध सुबहुमदितो दिक्तजघनैः मगासाभ्यैर्दिष्टोऽभ्यनशनकरा हारविदुतः ग्रीन्द्रावक्षिप्तोऽप्यहग परमात्मन्नयि विपो त्वयि न्यस्यात्मत्वात् किमपि न निपीठावभजत ततः शङ्काविष्टश्च पुनरति दुष्टोऽस्य जनकः कुरुख्यातकेह किल वरुणपाचैस्तमरुणत् क्रोच्छाचानित्वा
दैत्ये स पुनरनुकान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरम् रुषानन्दप्राहैनं कुलहदकस्ते फलमिति फलं मे वैकुण्ठस्तव स जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत् अरे क्वासौ सकल जगदात्मा हरिरिति प्रबिन्दे स्मस्तम्भं चलितकरवालो दिदिसुतः हतः पश्चात् विष्णो न हि वदितुमिच्छोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते. Sorry, Bhagini. Some of the places I'm not hearing it properly. Okay. Slova, you say first Okay. pada, first line. First pada, first line. Okay. Iranyakshe bodri pravara vapusha deva bhavata. Flawless, one mistake came on. Ipo Hiranyakshe, that is good. Third line. Hiranya prarambak Kashipuramara rati sadasi. Second sloka, third pada. Varallaptva tripto jagadiga bhavan nayakamitam. Okay. Actually, sorry. Second, third, okay. Okay, that's okay, Bhagini. Fourth sloka. Okay. Go with the first and fourth one, Bhagini. Tatosya prahallata samajani suto garpavasatau. Okay. Fourth pada, Bhagini. Kadatvat bhaktanau varata paramoda haranatam. Okay, Bhagini. And the fourth, I found it like little bit flowla. You are making some mistakes. Okay. And fifth, fourth and fifth. Okay. Fourth, third and fourth. Fourth and fifth, Bhagini. Sorry. Yeah, third and fourth, sorry. Okay. Kuru proktam chasa vitamitam. If you're there, we can't able to take a break, Bhagini. Inj. Guru proktanj. Not a makara. Correct. I made a mistake. Yeah. Guru proktan chasa vitamidama padraya dridamidya pakurvan sarvan tava sharana bhaktaiva vavrute. Okay. And sixth first line. Sixth first line. Atiteshu sreshthang kimati pariprishte tatana. Kimati kadiyadano. Kimiti. Atiteshu sreshthang kimiti pariprishte tanaye. Prishtetha tanaye. Okay. And seventh, second line. Second line. Okay. Greendra Vakshi. No. Sorry. That is third, Bhagini. Maha Satpair Tashtobya Nachana Grahara Vidutaha. Maha Sarpair Dashtopyana Shana Garahara Vidutaha. Maha Sapyair Tashtobya Sarpair, Bhagini. Sarpair. Maga Sarpair. Sarpair. Okay. Maga Sarpair Tashtobya Nashana Grahara Vidutaha. Gara, Bhagini. Garahara Vidutaha.
Okay, Bhagini. Second, eighth pada, eighth sloka, second pada. Kuruptya tatkehe kila varuna pachai tamarunat. I'm pachai, something I'm hearing it, Bhagini. I think probably I need to get used to your one. Pachai tamarunat. Shankara Sha. Shankara Sha. Make it as a known. At least I'm not hearing it properly. Okay. I'm doing 10th, third pada. Adapachat Vishnu. Adapachat. Adapachat Vishnu Nahivadi Tumi Chosmi Sagasa. Okay, Bhagini. I'm okay. Lot of things I marked them on. I go a little fast generally, that is maybe. No, fast, correct. As long as I'm hearing the word properly, that is good. Okay, Dhanyawad.